ओम श्री सुमुखशैतन्तशकपिलोकशकर्णकलम्बोधर शिबिकुटु बालचन्द्रो गजानन्द्वारशी वर्णनं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तैः लाभस्तेषां जयतेषां कुतः तेषां राजेषां दीप्रेषां हृदयस्तु जनार्दनाः वक्रतुण्डमाहाकायकोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। हरि ओम। गुरुदेवो महेश्वर गुरु साक्षात् तस्मै श्रीगुरुवे नमो नमः। हरि ओं। भूमो चन्दनेन त्रिगुणं षड्गुणं वर्तुलं शङ्खचरणीलिखित्वा सम्पूज्य भगवान् गन्धक्षते सम्पूज्य पुष्प आसनं पुष्प आसनस्योपरि ताम्रर्घपात्रं पात्रे पुष्पपवित्रं पवित्रस्तो वैष्णव्य वृषभाः पवित्रेण श्रुतिलक्ष्मीदेवी सन्नो देवीति जलं गङ्गे च यमुने शैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधं कुरु। गन्धाक्षतपत्रपुष्पतूष्णीं निक्षिप्य अर्घपात्रसुसम्पन्नमस्तु सुसम्पन्नमतेन जलेन आत्मानं प्रथमं सूर्य अर्घदान सामग्रीं सम्प्रोक्ष प्राणायामं विधाय ॐ विष्णवे नमः विष्णवे नमः विष्णवे नमः। गङ्गे यमुने शैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधं गङ्गा जय सरस्वती भारद्वाज सपरिवार तुलाराशि सपरिवार चतुर्थ शयिकारका देह सदाशिवत्रिमण्डलमध्यभर्तिं नारायणं सदृशाजनसन्निविश्वगीर्वान्मकरकुण्डलहारी हिरण्यमैवभूधृतशङ्खचक्रः पञ्चगुरुसायुवानन्दसङ्घप्रचोदयाः रक्षते आवाहनं स्मरं सूर्यनारायणाय नमः। नमः ययि सूर्यसहस्रांशो तेजोराशि च गर्भते अनुकम्पैवा भक्त्याग्रहणं दिवाकर नमोऽस्तु सूर्यनारायण नमोऽस्तु भानवे नमोऽस्तु वैश्वानरजातवेशं प्रतिकर्ण देवदेवादिदेवाय नमो नमस्ते। ॐ सूर्यनारायणाय नमः। गन्धं समर्पयामि नमो नमः। ॐ अक्षता समर्पयामि नमो भास्कर देवाय नमः। पुष्पाणि ॐ आकृष्णे नरजसा वर्तमानो निवेशेन वर्तन भर्तियञ्जय सविता देवो यानि भुवनानि वैष्णव कलिङ्गे गोत्र रक्तवानन्दिनाधिपति सूर्यनारायण भास्कराय नमो नमः। पृथिवी त्वेति मन्त्रस्य मेरुदृष्टिऋषितलं छन्दपूर्णे देवतासनोपवेशने विनियोगः। ॐ पृथिवी त्वया तथा लोकादेवी तं विष्णुः तथा तं च धारयमा नित्यं पवित्रं कुरुदासनम्। ॐ पृथिवी माते नमः। ॐ आधारशक्ते नमः। ॐ कुरुगाय नमः। कमलासनाय नमः। वाराह्ये धराह्ये पृथिवी माते नमो नमः। पुनरर्घं संस्थाप्य होमो चन्दनेन त्रिकोणं षट्कोणं वर्तुलं शङ्खजमेन आयुषते सम्पूज्य पुष्पासनासनशिवर्गपात्रं पात्रे पुष्पपवित्रं सन्नो देवी जलं गङ्गे च यमुनेश्वर गोदावरी सरस्वती नर्मदा सिन्धु कावेरी गन्धक्षितादिपत्र पुष्पतूष्णीं निक्षिप्य अर्घपात्र सुसम्पन्नमस्तु सुसम्पन्नं। हरि ओं। श्री भगवान विष्णुर्विष्णुर्विष्णुः नमः। परम् आत्मने श्री हरिहर ब्रह्म पुराण पुरुषोत्तमाय तस्य पृथिव्यायां जम्बूद्वीपे भारतवर्षे भरतखण्डे निखिलजनपावनः इन्द्रप्रस्थदेशे दक्षिण पश्चिम दिल्ली स्थिते।